श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसि चेत्कर्मणस्ते माता बुद्धिर्जनार्दना तत् किं कर्मणि गोरे मां नियोजयसि केशवा व्यामिस्त्रेणैव वाक्येन बुद्धिं मोहयसि व मे तदेकम् वद येन श्रीभगवानुवाचा लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघा ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न ना कर्मणामनारम्भात् नैष्कर्म्यां पुरुषोश्नुते न च संन्यासनादेवा सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्म कृतो कार्यते ह्यवसः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्या यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिद्याचारः उच्यते यस्वेन्द्रियाणि मनसा नियम्यारभतेऽर्जुना कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्यायोह्यकर्मणः शरीरयात्रापि च ते न प्रसिध्येत् अकर्मणः यज्ञादात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्धं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वं देवान् भावयतानेना ते देवा परस्परं भावयन्तः श्रेयः परमवाप्सदा इष्टान् भोगान् हि वो, वो देवाः दास्यन्ते यज्ञभाविताः तैद्यत्तानाप्रदा एभ्यो यो भुक्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तो मोक्ष्यन्ते सर्वकिल्बिषैः मुञ्जते ते त्वगम् पापाः हे पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञाद्भवति पज्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पादस जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते न कृते कश्चन न चास्य सर्वभूतेषु कश्चिदर्ध व्यपाश्रयः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः न कर्मणैव हि संसिद्धिम् आस्ति तास न कादयः लोकसङ्ग्रहमेवापि पश्यन् यद्यदाचरति श्रेष्ठः तत्त एवोत्तरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तामवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं वर्तेयं जातु कर्मण्यतन्द्रितः मम ते मनुष्यापाद्य सर्वसः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्याम् उपहन्यामि मां प्रजाः सक्ता कर्मण्यविद्वांसो यथा कुर्वन्ति भारता कुर्यात् विद्वांस्तदा सत् चिकीर्षुल्लोकसङ्ग्रहम् सबुद्धिभेदम् जनयेत् अज्ञानां कर्मसङ्गीनां जोषयेत् सर्वकर्माणि विद्वान् युक्ता समाचरम् प्रकृतैः क्रियमाणानि गुणैः कर्माणि सर्वसः अहंकाराविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मा विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः ते गुणकर्मसु तान् अकृष्णविदो मन्दान् कृष्णविद् न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निरासिर्निर्ममो भूत्वा युध्य स्वाभिगतज्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः सद्दावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदव्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानाविमूढांस्तान् विद्धिनष्ट न चेतसः सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषो व्यवस्थितो तोर्नावसमागछेत तौ तो हिपंथिनौ श्रेयान स्वधर्मो विगुण परधर्मा स्वधर्मे निधनम श्रेय परधर्मो भयाव अर्जुन उवाच अत के प्रयुक्त पापम चरति पूरुषा अनिच्छिन्न वाष्णेया बलादिव निजिता नुवाच काम एष क्रोध एष ह गुणसमुद्भवः महासनो महापाप्मा विध्येनमिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोऽल्भेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो वैत्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण ननेन ना च इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्वीमोहयात्येषः ज्ञानमावृत्य देहिनम् तस्मा त्वामिन्द्रियाण्यादो नियम्या परतर्षभा पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनस्सस्थूपरा बुद्धिः बुद्धे परतस्तु सः एवम् बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुम् महाबाहो कामरूपं दुरासदम् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु